ॐ साम्ब सदाशिवाय नमः। अथ श्री शिवरक्षाकवचस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्यः ऋषिः श्री सदाशिवो देवता अनुष्टुप्छन्दः श्री सदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। ॐ साम्ब सदाशिवाय नमः। ॐ चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गंगाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातेर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधराशितिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वर जंघे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धु सर्वांगानि सदाशिवः एता शिवबलोपेतां रक्षाम्यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाध्या त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षा यथादिशम् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। इति श्री याज्ञवल्क्यः प्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्। श्री साम्ब सदाशिवाय नमः।